अभिवादये अहमस्मि नीतीश भारद्वाज। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। सर्वादौ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः 10:00 नवदेहल्याः भारतमण्डपे जनपदन्यायपालिकायाः राष्ट्रीयसम्मेलनस्य उद्घाटनं कुर्यात्। एतदवसरे प्रधानमन्त्री भारतस्य उच्चतमन्यायालयस्य स्थापनायाः 75 वर्षाणां पूर्तिमालक्ष्य पत्राचारचिटिकां पणकं च प्रवर्तयेत्। प्रधानमन्त्री नरेन्द्र मोदी अद्य दृश्यश्रव्यमाध्यमेन त्रिभ्यः वन्दे भारत इत्याख्य रेलयानेभ्यः हरितपताकां प्रदर्शयेत्। एतानि वन्दे भारत यानानि चेन्नई एग्मोर् नागरकोइल् मदुरै बेङ्गलूरु छावनी मेरठ लखनऊ मार्गेषु धावयिष्यन्ति। पश्चिमबङ्गाले अद्य टीएमसी दलस्य राज्यव्यापी विरोधप्रदर्शनम्। केन्द्रात् बलात्कारिभ्यः मृत्युदण्डाय मार्गेषु अवतरिष्यति टीएमसी दलं। तत्रैव दिल्ली मेडिकल एसोसिएशन इत्यस्यापि अस्ति शान्तियात्रा। चक्रवात झञ्झावातः अस्ना इति ओमानं प्रतिवर्धितः। गुजरातस्य कच्छ इत्यत्र नाभवत् कश्चन विशिष्टः प्रभावः। तत्रैव राज्ये महद्वर्षाभिः अनेकेषु नगरेषु सहस्राधिकग्रामेषु जलमयी स्थितिः। अद्य उत्तरप्रदेशे भाजपादलस्य कोष्ठस्तरीया कार्यशाला भवेत्। इयं कार्यशाला उत्तरप्रदेशस्य समस्तेषु 62,000 मतदानकेन्द्रेषु एकेन सह भविष्यति। सदस्यताभियानम् आश्रित्य रणनीत्यै अन्तिमरूपं प्रदास्यते। पेरिस् पैरालम्पिक् प्रतियोगितासु धनुर्धरः राकेश कुमारः प्रागुपान्त्यचक्रे प्राप्तः। पञ्चमे वरीयता प्राप्तस्य राकेशस्य आगामी क्रीडा इण्डोनेशिया दलस्य केन् स्वागुमिलाङ्ग् इत्येतेन सह। अथ वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य सायं नवदेहल्यां दि इकोनॉमिक टाइम्स वर्ल्ड लीडर्स फोरम इत्येतस्य अध्यक्षतां कुर्यात्। प्रथमवारम् आयोज्यमानमेतत् फोरम इति विश्वस्य वैश्विक निवेशकान्, नीतिनिर्मातॄन्, व्यापारिकप्रमुखान्, उद्यमिनश्च एकेन सह आनेतुं कार्यं करिष्यति। एतत् क्रमिकः विषयोऽस्ति यत् वैश्विकसमृद्ध्यै नेतृत्वम् इति। एतस्मिन् आयोजने भारतस्य तीव्रगत्या वर्धमानार्थिकप्रगत्या उत्पन्नावसरेषु चर्चायै संवादाय मञ्चं प्रदास्यति। प्रधानमन्त्री नरेन्द्र मोदी अद्य दृश्यश्रव्यतन्त्रमाध्यमेन त्रिभ्यः वन्दे भारत इत्याख्य रेलयानेभ्यः हरितपताकां प्रदर्शयेत्। एतानि वन्दे भारतयानानि चेन्नई एग्मोर् नागरकोइल् मदुरै बेङ्गलूरु छावनी मेरठ लखनऊ मार्गेषु धाविष्यन्ति। एतेषाम् आरम्भेन यत्र जनाः लाभान्विताः भविष्यन्ति तत्रैव यात्राकालेऽपि क्षयो भविष्यति। एतानि नवीनानि वन्दे भारत रेलयानानि क्षेत्रीयजनेभ्यः तीव्रगत्या सुविधया च यात्रां विधातुं विश्वस्तरीयसेवाः प्रदास्यन्ति। अथापि त्रयाणां राज्यानाम् उत्तरप्रदेश, तमिलनाडु, कर्णाटकानां जनानां दीर्घकालिकयाचनां च पूरयिष्यन्ति। एतेषां वन्दे भारत एक्सप्रेस रेलयानानाम् आरम्भेन नियमितयात्रीणां, व्यापारिणाम्, उद्यमिनां, छात्राणां च आवश्यकताः पूर्णाय रेलसेवायाः नवीनस्य मानकस्य शुभारम्भः भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः 10:00 नवदेहल्याः भारतमण्डपे जनपदन्यायपालिकायाः राष्ट्रीयसम्मेलनस्य उद्घाटनं कुर्यात्। एतदवसरे प्रधानमन्त्री भारतस्य उच्चतमन्यायालयस्य स्थापनायाः 75 वर्षाणां पूर्तिमालक्ष्य पत्राचारचिटिकां पणकं च प्रवर्तयेत्। भारतस्य उच्चतमन्यायालयेन आयोजितेऽस्मिन् द्विदिवसीये सम्मेलने 5 कार्यसत्राणाम् आयोजनं भविष्यति, यत्र जनपदन्यायपालिकया सम्बद्धेषु विषयेषु यथा मानवसंसाधने सर्वेभ्यः समावेशि न्यायालये, न्यायिकसुरक्षायां, न्यायिककल्याणे, प्रकरणप्रबन्धने, न्यायिकप्रशिक्षणे च विचारविमर्शः, चर्चा च भविष्यति। एतस्मिन् उद्घाटनकार्यक्रमे भारतस्य मुख्यन्यायाधीशः, उच्चतमन्यायालयस्य अन्ये न्यायाधीशाः,
केन्द्रीय विधि न्याय राज्यमन्त्रिणः स्वतन्त्रप्रभारः भारतस्य अटर्नी जनरल इत्यसौ उच्चतमन्यायालयस्य बार एसोसिएशन इत्येतस्य संघस्य अध्यक्षः भारतीयस्य बार काउन्सिल इत्येतस्य च अध्यक्षोऽपि भागं ग्रहीष्यति। प्रधानमंत्री नरेंद्र मोदी विपक्षस्य कट्वालोचनां विहितवान्। सः उक्तवान् यत् अस्माकं संस्काराः पृथक् सन्ति, वयं ते न स्मः ये आगते हि दिवसे महापुरुषाणाम् अपमानं कुर्वन्ति। प्रधानमंत्री सिन्धुदुर्गे छत्रपति शिवाजिनः मूर्तेः क्षतौ दुःखं प्रकटयन् उक्तवान् यत् शिवाजिनम् असौ आराध्यं मन्यते, मूर्तेः क्षतिपरायां घटनायाम् असौ क्षमां याचते। पिछले दिनों सिंधुदुर्ग में जो हुआ, मेरे लिए, मेरे सभी साथियों के लिए छत्रपति शिवाजी महाराज ये सिर्फ नाम नहीं है। हमारे लिए छत्रपति शिवाजी महाराज ये सिर्फ राजा महाराजा राजपुरुष मात्र नहीं है। हमारे लिए छत्रपति शिवाजी महाराज आराध्य देव है। और मैं आज सर झुका करके मेरे आराध्य देव छत्रपति शिवाजी महाराज की उनके चरणों में मस्तक रख के माफी मांगता हूं। अद्य उत्तरप्रदेशे भाजपादलस्य कोष्ठस्तरीया कार्यशाला भवेत्। सदस्यताभियानमाश्रित्य भाजपादलस्य कोष्ठस्तरीयकार्यशालायाः अद्य आयोजनमस्ति। इयं कार्यशाला उत्तरप्रदेशस्य समस्तेषु 62,000 मतदानकेन्द्रेषु एकेन सह भविष्यति। कोष्ठस्तरीयकार्यशालायां सदस्यताभियानमाश्रित्य रणनीत्यै अन्तिमरूपं प्रदास्यते। एतस्याः रणनीतेः अनुसारं भाजपादलस्य नेता कार्यकर्तारः कोष्ठस्तरे सदस्यान् विधास्यन्ते। भाजपादलम् उत्तरप्रदेशे एतदर्थं 527 शक्तिकेन्द्राणि सहायकानि स्युः। उपराष्ट्रपतिः जगदीप धनखडः अद्य देहरादूनस्थिते CSIR भारतीय पेट्रोलियम संस्थानं गच्छेत्। उपराष्ट्रपतिः तत्र कार्यरतवैज्ञानिकैः, शिक्षकैः, छात्रैः सह संवादं करिष्यति। केन्द्रीय आयुष मंत्री प्रतापराव जाधवः शुक्रवासरे अखिल भारतीय आयुर्वेद संस्थानं गतवान्। केन्द्रीय आयुष मन्त्रिणः पदभारं गृहीत्वा मन्त्रीरूपेण प्रतापराव जाधवः प्रथमवारं सम्पूर्णं परिसरस्य निरीक्षणं कृतवान्। अत्र अध्ययनं कुर्वद्भिः छात्रैः सह अपि तत्र संवादं कृतवान्। केन्द्रीय आयुष मन्त्री प्रतापराव जाधवः उक्तवान् यत् संस्थानम् अनारतं जनहिताय कार्यं कुर्वदस्ति। भारतस्य परम्परागत स्वास्थ्य प्रगतिः अग्रे वर्धयति। प्रधानमन्त्रिणः नरेन्द्रमोदिनः उद्देश्यमस्ति यत् भारतस्य पारम्परिक स्वास्थ्य व्यवस्थायाः आयुर्वेदस्य च विकासः प्रचारश्च भवेत्। अखिल भारतीय आयुर्वेद संस्थानम् एतस्यां दिशि कार्यं कुर्वदस्ति। आयुष मंत्री होने के नाते पहली बार जो हमारा अखिल भारतीय आयुर्वेदिक संस्थान जो हमारे दिल्ली में बना है और बहुत ही अच्छी तरह से काम कर रहा है। ये आयुर्वेद का अखिल भारतीय संस्थान पहला यहाँ पर दिल्ली में खोला गया और अच्छी तरह से चल रहा है। और इसे देखने के लिए हमारे देश की महामहिम राष्ट्रपति द्रौपदी मुर्मू जी भी यहाँ पर आने की उन्होंने खुद हमसे पहल की है कि मुझे ये अखिल भारतीय आयुर्वेदिक संस्थान मुझे देखना है। शुक्रवासरे सायं असना नामाख्यः चक्रवातः गुजरात राज्यात् अग्रे वर्धितः। अनेन चक्रवातेन प्रभावितक्षेत्रेषु गभीरः प्रभावः न कृतः। गुजरातस्य कच्छ तटसमीपे दिवसे निर्मितः असना चक्रवातः अरब सागरे प्रवृष्टः। तटीयराज्ये क्षतिः नास्ति। तत्र चक्रवातः अधुना ओमान देशं प्रति गतः। राज्ये अधुना प्रचण्डवृष्ट्या अनेकेषु नगरेषु सहस्रेषु ग्रामेषु च जलप्लवस्थितिः अस्ति।
राज्यस्य आपत्कालिकपरिचालनकेन्द्रेण उक्तं यत् राज्ये अद्यावधि प्रायः 11% वर्षा अभवत् तथा च सितम्बर मासस्य 5 दिनाङ्कं यावत् अतिवृष्टिः भविष्यति। वडोदरायामपि अधुना स्थितिः समीचीना दृश्यते। राष्ट्रीय स्वयंसेवक संघस्य अखिल भारतीय समन्वय सभा केरलस्य पलक्कड जनपदे अद्य आरभते। संघस्य अखिल भारतीय प्रचार प्रमुखः सुनील अम्बेकरः पलक्कड नगरे वार्ताहर सम्मेलने एतस्याः सभायाः विषये सूचितवान् आसीत्। एतस्यां सभायां राष्ट्रीय महत्त्वस्य विविध विषयाः चर्चिष्यन्ते। सम्बद्धानां संस्थानाम् अनुभवानाम् एकीकृत राष्ट्रीय दृष्टिकोण निर्माणार्थं च अत्र चर्चा भविष्यति। सुनील अम्बेकरः उक्तवान् यत् यद्यपि सर्वाः संस्थाः संघप्रेरिताः सन्ति तथापि एताः संस्थाः सुदृढं कृत्वा वयं विस्तारयामः। एतस्यां सभायां 32 संघसम्बद्धसंस्थाः भागं गृह्णन्ति, येषु एतेषां संस्थानाम् अखिल भारतीयाध्यक्षाः, सङ्घटनमन्त्रिणः, अन्ये च राष्ट्रीयस्तरस्य अधिकारिणः उपस्थिताः भविष्यन्ति। एतस्यां सभायां विभिन्नसंस्थानाम् आहत्य 30 प्रतिनिधयः, 90 राष्ट्रीयस्तरस्य संघस्य पदाधिकारिणः च भागं गृह्णन्ति। त्रिदिवसीय सभायाम् अस्यां सरसङ्घचालकः डॉक्टर मोहन भागवतः, सरकार्यवाहः दत्तात्रेयः होसबौले, सर्वेपि कार्यविभागप्रमुखाः च भागं गृह्णन्ति। कोलकातायां जाते दुष्कर्म हत्या प्रकरणे देशे विरोधप्रदर्शनं सततं भवति। भाजपादलं सततं विरोधप्रदर्शनैः प्रदेशप्रशासनात् महिलाः प्रति जघन्यापराधान् आदाय प्रश्नान् कुरुते। भाजपादलस्य कथनमस्ति यत् प्रदेशे विधिव्यवस्था नाम नास्ति किञ्चित् वस्तु। तत्रैव एतस्मिन् प्रकरणे तृणमूल कांग्रेस् दलं स्वीयं सर्वतः अवशेषं कर्तुं यतते। तथापि अद्य प्रदेशे विरोधप्रदर्शनं कर्तुं गच्छति। केरले वामपन्थी प्रशासनस्य समस्याः वर्धमानाः सन्ति। तत्र एकया अभिनेत्र्या LDF दलस्य विधायकः मुकेशः बलात्कारारोपेण आरोपितः। एतस्य विधायकस्य नाम एतस्मिन् प्रकरणे आगमनान्ते विधायकस्य पदत्यागस्य याचना क्रियते। भाजपादलस्य आरोपः अस्ति यत् LDF UDF दले एतस्मिन् मिलित्वा राजनीतिं कुरुतः। हेमासमितेः प्रतिवेदने अभिनेत्रीणां यौनशोषणस्य प्रकरणं सम्मुखमागतम्। शुक्रवासरेपि प्रमुखचलच्चित्राभिनेत्रीं जयसूर्यां विरुद्ध्य यौनोत्पीडनस्य प्रकरणं सम्मुखमागतम्। I completely stand with the women who have been through this very heart gut-wrenching ordeal. But we need to need both the sides. So I have been discussing this since the HEMA commission reports have come out, and I have been saying the same thing, that whatever the circumstances may be, a woman always has a choice to say no. My question to the government of Kerala would be, why were you sleeping over this report for the last 5 years? प्रिय वीक्षकाः, वार्तावल्याः च समीक्षकाः, अत्र भवतः सर्वान् संस्कृतानुरागिजनान् वयं सविनयं स्मारयामः यत् वार्तावल्याः नवाङ्कम् अद्य पूर्वतः विनिर्धारिते काले अर्थात् सायं 6:30 भवन्तः द्रष्टुं शक्नुवन्ति। एतस्य च पुनः प्रसारणं रविवासरे प्रातः 7:30 भविष्यति। सुखानां तुष्टिरुत्तमा। अद्यत्वे संस्कृतसम्बद्धेषु क्षेत्रेषु संस्कृतभाषां च प्रति वैदेशिकानामपि रुचिः वर्धमाना दरीदृश्यते एव। I was very honored and surprised when Shri Narendra Modi, Prime Minister of India, mentioned our modest initiative in his talk. अहमात्मा गुडाकेश सर्वभूताशयस्थितः। वार्तासंस्करणमेतत् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।